ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता एकादशोऽध्यायः एकादशोऽध्यायः विश्वरूपदर्शनयोगः। विश्वरूपदर्शनयोगः। अर्जुन उवाच। अर्जुन उवाच। नमः पुरस्तादतपृष्ठतस्ते। नमः पुरस्तादतपृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्वा। नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यामितविक्रमस्त्वम्। अनन्तवीर्यामितविक्रमस्त्वम्। सर्वं समाप्नोषि ततोऽसि सर्वः। सर्वं समाप्नोषि ततोऽसि सर्वः। नमः पुरस्तादतपृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्वा। नमः पुरस्तादतपृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। नमः पुरस्तादतपृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। नमः पुरस्तादतपृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा प्रसभं यदुक्तम्। सखेति मत्वा प्रसभं यदुक्तम्। हे कृष्ण हे यादव हे सखेति। हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदम्। अजानता महिमानन्तवेदम्। मया प्रमादात् प्रणयेन वापि। मया प्रमादात् प्रणयेन वापि। सखेति मत्वा प्रसभं यदुक्तम्। हे कृष्ण हे यादव हे सखेति। सखेति मत्वा प्रसभं यदुक्तम्। हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि। अजानता महिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि। सखेति मत्वा प्रसभं यदुक्तम्। तम हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि। सखेति मत्वा प्रसभं यदुक्तम्। हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि। यच्चावहासार्थमसत्कृतोऽसि। यच्चावहासार्थमसत्कृतोऽसि। विहारशय्यासनभोजनेषु। विहारशय्यासनभोजनेषु। एकोतवाप्यच्युत तत्समक्षम्। एकोतवाप्यच्युत तत्समक्षम्। तक्षामये त्वामहमप्रमेयम्। तत्क्षामये त्वामहमप्रमेयम्। यच्छावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु। यच्छावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु। एकोऽथवाप्यच्युत तत्समक्षन्तक्षामये त्वामहमप्रमेयम्।
एकोऽथ वाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम्। यच्छावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथ वाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम्। यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथ वाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम्। पितासि लोकस्य चराचरस्य पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यव्यतिकः कुतोऽन्यः न त्वत्समोऽस्त्यव्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव लोकत्रयेऽप्यप्रतिमप्रभाव। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यव्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव न त्वत्समोऽस्त्यव्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यव्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव। पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायम् तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् प्रियः प्रियायार्हसि देव सोढुम् तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम्। हरिः ॐ तत्सत् हरिः ॐ तत्सत्।